उदौरदोइनो भुव अग्निर्ददादवेशजम् ओम नामदवेनाशाय नाशाय संप्रथमे प्रापाय प्रापाय सकलमनोरथसादाय सादाय ये ये हिवां श्री दुर्गा देवी शरणमः प्रपद्ये श्री पंचदुर्गा परमेश्वरी नमो नमः इंद्रक्षत्रददानवर्णो विजिञ्जतो शत्रुमोनिनायाद यत्त्वं ब्रह्मदेयदा ओम नामदवेनाशाय नाशाय संप्रथमे प्रापाय प्रापाय सकलमनोरथसादाय सादाय ये ये हिवां श्री दुर्गा देवी शरणमः प्रपद्ये श्री पंचदुर्गा परमेश्वरी नमो नमः ये ये हिवां श्री दुर्गा देवी शरणमः श्री पंचदुर्गा परमेश्वरी नमो नमः श्री पंचदुर्गा परमेश्वरी संपदमे प्रापाय प्रापाय सकलमनोरथसाधय साधय ये ये ओम ह्रीं दुर्गा देवी नमोस्तुते ह्रे पंचदुर्गा परमेश्वरी नमो नमः ह्रे पंचदुर्गा परमेश्वरी ओम नामदमे नाशाय नाशाय संपदमे प्रापाय प्रापाय सकलमनोरथसाधय साधय ये ओम ह्रीं दुर्गा देवी नमोस्तुते ह्रे पंचदुर्गा परमेश्वरी नमो नमः श्री पंचदुर्गा परमेश्वरी तर्पयामि प्रदक्षिणा नमस्कार समर्पयामि।
ॐ योपां पुष्पं मेद योपामायतनं मेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्निरायतनं मेद आयतनवान् भवते आपो वै अग्निरायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते यच्चन्द्रमसा आयतनं वेद आयतनवान् भवते आपो वै चन्द्रमसा आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वा भवमायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते वायुप्रेमा धूपं दर्शयामि प्रेमा दीपं दर्शयामि जलकण्ठं ओम नमः जातवेदो मावाहं तामं मावह जातवेदो लक्ष्मीमनस्पाटि श्रीर्वर्चश्च मायुषमारोग्यमाविदात्तमानो हीयते धनं धारतं मत्तरं दीर्घमायुः मनस्सङ्कल्प इष्टार्थसिद्धिरस्तु
ಉತ್ತರೋತ್ತರ ನಮ್ಮ ಸಂಸ್ಥೆಯನ್ನು ಬೆಳಗಾದುಕೊಂಡು ಸಂಸ್ಥೆ ಕಾವಲು ಅದರ ಆಡಳಿತ ವರ್ಗ ಕಾವಲು ಯಜಮಾನ ವರ್ಗ ಕಾವಲು ಕೆಲಸ ಕಾರ್ಯ ಮಾತ ಮಲ್ತೊಂದು ಬರುವ ಚಿತ್ರ ಸಿಬ್ಬಂದಿನ ಕಾವಲು ಬರಪುರ ಚಿತ್ರ ಸಮಸ್ತ ಇಷ್ಟ ಮಾತ ಪರಿಹಾರವನ್ನು ಮಾಡಿಕೊಂಡು ಮಾತರಿಗಳ ಪೂರ್ಣಾಂಶ ಸಂಸ್ಥೆಯನ್ನು ಎಡ್ಡ ರೀತಿಯಲ್ಲಿ ಬೆಳಗಾದುಕೊಂಡು ಕೊಡಲು ಮಹಾದಾಯದ ಪ್ರಾರ್ಥನವಂತುಗಳು ಚಿತ್ರ ಪುಣ್ಯ ಪ್ರಸಾದ ಓಂ ದ್ರೈರ್ವರ್ಚಸ್ವವಾಯುಷ್ಯಮಾರೋಗ್ಯಮಾವಿದಾತ್ಮನಾರ್ವಹೀಯತೆ ಧನಂ ಧಾನಂ ಭಜುಗೋತ್ರವಾದಂ ದತಾಂ ಮತ್ಕರಂ ದೀರ್ಘವಾಯುಃ ಮನಸ್ಸಂಕಲ್ಪ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿರಸ್ತು हिरण्यगर्भगर्भस्थं भीमाबीजवासु अनन्तपुण्यफलप्रदानेन मदच्छान्तिफलेन दक्षिणां प्रवर्तयामि गुरुणानुग्रहं